श्रीसरस्वत्यै नमः अथ नीलसरस्वतीस्तोत्रं घोररूपे महारावे सर्वशत्रुभयङ्करे भक्तेभ्यो वरदे देवे त्राहि मां शरणागतम् ॐ सुरा सुरार्चिते देवे सिद्धगन्धर्वसेविते जाड्यपापहरे देवि प्राहि मां शरणागतं जटाजूटशमायुक्ते लोलजिह्वान्तकारिणि द्रुतबुद्धिकरे देवि पराहि मां शरणागतं शौम्यक्रोधरे रूपे चण्डरूपे नमोऽस्तु ते दृष्टिरूपे नमस्तुभ्यं त्राहिमां शरणागतं जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हरमे देवि त्राहि मां शरणागतम् वं ह्रूं ह्रूं कामये देवि वलिगोमप्रिये नमः उग्रतारे नमो नित्यं प्राहिमां मां शरणागतम् बुद्धिम् देहि यशो देहि कवित्वम् देहि देहि दे मे मूढत्वम् च हरे देवे पराहि मां शरणागतम् इन्द्रादिबिलसद्वन्द्या वन्दिते करुणामयी तारे तारादिनाथः क्षेत्रा इमां शरणागतम् अष्टम्यां च चतुर्दश्यां नवम्यां यः पठे नरः षण्मासैः सिद्धिमाप्नोति नात्रकार्या विचारणा मोक्षार्थे लभते मोक्षम। धनार्थे लभते धनं विद्यार्थे लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेद्यस्तु तत्तं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति ज्ञा प्रजायते पीडायां वापि सङ्ग्रामे जाड्ये दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्यस्तुत्वा च योनिमुद्रां प्रदर्शयेत् इति स्त्रीनीलसरस्वतीस्तोत्रम् सम्पूर्णम्